ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः, मन की बात इत्यस्मिन् उपक्रमे भवतां स्वागतम् अभिनन्दनं च। एतस्मिन् समये विश्वस्मिन् पेरिस् ओलिम्पिक्स् इति विषयः चर्चायामस्ति। ओलिम्पिक्स् क्रीडाः अस्माकं क्रीडकेभ्यः विश्वपटले त्रिवर्णिक ध्वजोत्तोलनाय अवसरं ददति, देशाय किमपि साधयितुम् अवसरं कल्पयन्ति। भवन्तः अपि अस्माकं क्रीडकानाम् उत्साहं वर्धयन्तु। चीयर फॉर भारत इति। सखायः, क्रीडा जगतः ओलिम्पिक्स् क्रीडाभ्यः पृथक् कतिपयेभ्यः दिनेभ्यः पूर्वं गणित क्षेत्रेपि ओलिम्पिक् सदृशम् एव इंटरनेशनल मैथमेटिक्स ओलिम्पियाड इति नामधेयं महायोजनम् अभवत्। एतस्मिन् आयोजने भारतस्य विद्यार्थिनः अत्युत्कृष्टं प्रदर्शनं कृतवन्तः। एतस्मिन् च श्रेष्ठ प्रदर्शनं कुर्वता अस्मद्दलेन 4 स्वर्णपदकानि, 1 रजतपदकं च समर्जितानि। इंटरनेशनल मैथमेटिक्स ओलिम्पियाड इत्यस्मिन् आयोजने शताधिकानां देशानां युवानः सहभागं कुर्वन्ति। आहत्य ओवरऑल टैली इत्यस्मिन् अस्माकं दलं शीर्षस्थेषु 5 दलेषु सम्मिलितम् अभवत्। देशस्य गरिम्णः वर्धकानाम् एतेषां विद्यार्थिनां नामानि इमानि सन्ति। पुणेवासी आदित्य वेंकट गणेशः, पुणे वास्तव्यः एव सिद्धार्थ चोपड़ा इत्येषः, दिल्ल्याः अर्जुन गुप्ता, ग्रेटर नोएडातः कनव तलवारः, मुम्बय्याः रुशील माथुरः, गुवाहाट्याः च आनंदो भादुरी इति। सखायः, अद्य मन की बात कार्यक्रमे अहम् एतान् युव विजेत्रीन् विशेष रूपेण आहूतवान्। एते सर्वे अधुना दूरवाण्या अस्माभिः सह विद्यन्ते। प्रधानमंत्री वर्य, नमो नमः मित्राणि। मन की बात कार्यक्रमे भवतां सर्वेषां मित्राणां हृदा स्वागतम्। कथं सन्ति भवन्तः सर्वे? विद्यार्थिनः, वयं कुशलिनः स्मः महोदय। प्रधानमंत्री वर्यः, मित्राणि, मन की बात कार्यक्रमद्वारा देशवासिनः भवतां सर्वेषाम् अनुभवान् ज्ञातुम् उत्सुकाः सन्ति। अहम् आदित्य सिद्धार्थाभ्यां सह सम्भाषणम् आरभे। भवन्तौ पुणे नगर स्थितौ वर्तेते। सर्वादौ भवन्तौ एव पृच्छामि, ओलिम्पियाड इति प्रतियोगितायाः काले भवन्तौ यत् अनुभूतवन्तौ तत्सर्वम् अस्मानपि विज्ञापयताम्। आदित्यः, बाल्यादेव मम रुचिः गणितशास्त्रे आसीत्। 6ठ कक्षायाः मम अध्यापकः एम प्रकाशवर्यः मां गणितम् अपाठयत्। एतस्मै च शास्त्राय मम रुचिम् अवर्धापयत्। शिक्षितुं पठितुं वा अहम् अवसरं प्राप्तवान् आसम्। प्रधानमंत्री वर्यः, भवतः मित्रस्य कः अभिप्रायः अस्ति? सिद्धार्थः, महोदय, अहं पुणे नगरतः सिद्धार्थः अस्मि। अहम् इदानीं 12वीं कक्षाम् उत्तीर्णवान्। एषः मम द्वितीयः अवसरः आसीत् यदा अहम् IMO इति अन्ताराष्ट्रिय गणितोलिम्पियाड इत्यत्र भागम् अभजे। ममापि बाल्यादेव गणितशास्त्रे अत्यासक्तिः आसीत्। आदित्येन सह यदा अहम् 6ठ कक्षायाम् अधीयानः आसम् तदा एम प्रकाश गुरुणा एव आवां प्रशिक्षितौ। आवाभ्याम् अत्यन्तं सहायता तेन गुरुणा प्रदत्ता। अधुना महाविद्यालयीय शिक्षार्थम् अहम् CMI इत्यत्र प्रविशामि। अध्ययनार्थं गणितशास्त्रं, संगणकीय विज्ञानं च आश्रये। प्रधानमंत्री वर्यः, अस्तु, अहं सूचितः यत् अर्जुनः अधुना गांधीनगरे अस्ति। कनवः च ग्रेटर नोएडातः एव। अर्जुन अथ कनव, वयम् ओलिम्पियाड विषये काञ्चित् चर्चां कृतवन्तः। परं भवन्तौ स्वीय सज्जताकालेन सम्बद्धं कमपि विषयम् उत कञ्चन विशेषानुभवं यदि विज्ञापयतः तर्हि अस्माकं श्रोतारः सन्तुष्टाः भवेयुः। अर्जुनः, नमस्ते महोदय, जय हिंद इति। अहम् अर्जुनः वदन् अस्मि। प्रधानमंत्री वर्यः, जय हिंद अर्जुन। अर्जुनः, अहं दिल्ली नगरे वसामि। मम माता श्रीमती आशा गुप्ता दिल्ली विश्वविद्यालये भौतिकशास्त्र विषयस्य आचार्या अस्ति। मम पिता श्रीमान् अमित गुप्ता च चार्टर्ड अकाउंटेंट इति लेखाकारः अस्ति। अहम् अत्यन्तं गौरवान्वितः यतः स्वदेशस्य प्रधानमन्त्रिणा सह सम्भाषमाणः अस्मि। प्रप्रथमं तु अहं स्वीय सफलतायाः श्रेयः पितृभ्याम् अर्पयामि।
अहं चिन्तयामि यदा एकस्मिन् परिवारे कश्चन सदस्यः एतादृश्याः कस्याश्चित् प्रतियोगितायाः सज्जतां करोति तदा केवलं सः सदस्यः एव संघर्षं न करोति, तेन सह समग्र परिवारः एव संघर्षशीलः भवति। अनिवार्यरूपेण समाधातुम् अस्माकं हस्ते यत् प्रश्नपत्रं भवति ततः तिस्रीणां समस्यानां समाधानाय अस्माकं पार्श्वे 4.5 होरावधिकः कालः भवति। नाम एकस्यै समस्यायै 1.5 होरा भवति सामान्यतः। एतेन अवबोधः स्यात् यत् कथं कालाववण्टनम् अस्माभिः क्रियते। एतदर्थम् अस्माभिः गृहेषु महान् श्रमः करणीयः भवति। समस्या समाधानक्रमे होराः अतीताः भवन्ति। कदाचित् एकस्यां समस्यायाम् एकं दिनं न एतावदेव अपितु 3 दिनानि अपि अतीतानि भवन्ति। अभ्यासनिमित्तं वयम् अन्तर्जालमाध्यमेन समस्यानाम् अन्वेषणं कुर्मः, विगतवर्षाणां समस्यानाम् अभ्यासं कुर्मः। एवं प्रकारेण च यथाक्रमं शनैः शनैः परिश्रमम् आचर्य अस्माकम् अनुभवम् अभ्यासं च वयं वर्धयामः। समस्या समाधान योग्यता अस्मभ्यं सर्वथा अनिवार्या भवति, या न केवलं गणितशास्त्रे अपितु जीवनस्य प्रत्येकस्मिन् क्षेत्रे अस्माकं सहयोगं करोति इति। प्रधानमन्त्रीवर्यः: अस्तु, कनवः कमपि विशिष्टम् अनुभवं वक्तुं शक्नुयात् किम्? सज्जताक्रमे किमपि विशिष्टं यत् ज्ञात्वा अस्माकं युवानः तुष्टाः भवेयुः? कनव तलवारः। मम नाम कनव तलवारः। अहम् उत्तर प्रदेशस्य ग्रेटर नोएडा स्थाने वसामि। 11 कक्षायाः च छात्रः अस्मि। गणितशास्त्रं मम प्रियः विषयः अस्ति। बाल्यादेव गणितं मह्यं रोचते। तदा मम पिता मद्द्वारा प्रहेलिका समाधानं कारयति स्म, येन मम रुचिः एतस्मिन् विषये अभिवृद्धा। अहम् ओलम्पियाड् परीक्षायाः सिद्धतां 7 कक्षायाम् एव आरब्धवान् आसम्। एतस्मिन् च मम भगिन्या महद् योगदानमस्ति। मम पितरौ अपि सर्वदा मम उत्साहवर्धनपूर्वकं सहयोगं कृतवन्तौ। HBCSE इति संघटनम् एनाम् ओलम्पियाड् परीक्षाम् आयोजयति। एषः च 5स्तरीयः क्रमः अस्ति। विगते वर्षे मम चयनं दले न जातम्। अहम् यद्यपि अत्यन्तं निकटे आसम् तथापि न जातम्, अतः दुःखितः आसम्। तदा मम पितरौ मां शिक्षितवन्तौ यत् वयं जिताः भवामः उत शिक्षिताः भवामः। यात्रा महत्वपूर्णा भवति, न तु सफलता। अतः एतावदेव अहं कथयितुम् इच्छामि। लव व्हाट यू डू एंड डू व्हाट यू लव। अर्थात् यत् क्रियते तस्मिन् रुचिं सन्धारयन्तु, अथ च तत् कुर्वन्तु यत् भवद्भ्यः रोचेत। यात्राक्रमः महत्वपूर्णः भवति, न तु सफलता। यदि वयं विषयानुरक्ता भवामः तर्हि सफलतां निश्चयेन प्राप्नुयाम। अतः परीक्षा यात्राक्रमे आनन्देन रमन्तामिति। प्रधानमन्त्रीवर्यः: कनव, भवान् तु गणितशास्त्रे रुचिं धत्ते, भाषणं तथा कुर्वन् अस्ति, यथा साहित्ये अपि भवान् रुचिमान् भवेत्। कनव तलवारः: आम् महोदय, अहं बाल्यावस्थातः एव वादविवाद स्पर्धासु वाचन स्पर्धासु च सहभागं करोमि स्म। प्रधानमन्त्रीवर्यः: उत्तमम्। अधुना वयम् आनन्दो इत्यनेन सह सम्भाषणं करवामः। आनन्दो, भवान् अधुना गुवाहाट्याम् अस्ति। भवतः मित्रं रुशीलः मुम्बय्याम् अस्ति। मम प्रश्नः भवन्तौ आलक्ष्य अस्ति। पश्यन्तु, अहं परीक्षा पे चर्चा इति कार्यक्रमं तु करोमि एव। परीक्षा पे चर्चा कार्यक्रमात् ऋते अन्य कार्यक्रमेषु अपि अहं विद्यार्थिभिः सह संवादं करोमि। बहवः छात्राः गणितशास्त्रात् बिभ्यन्ति। गणितस्य नामश्रवणमात्रेण एव व्याकुलाः भवन्ति। भवन्तो विज्ञापयतां कथं नाम ते गणितशास्त्रेण मैत्रीं कुर्युः। रुशीलमाथुरः: महोदय, अहं रुशीलमाथुरः अस्मि। यदा वयं बालाः भवामः, यदा च एडिशन इति योजन सिद्धान्तं पठामः, तदा शिक्षकः आकलनं बोधयति। परम् एतत् कदापि न बोध्यते यत् आकलनं किमर्थं भवति। यदा वयं कंपाउंड इंटरेस्ट इति चक्रवृद्धि कुसीदस्य सिद्धान्तं पठामः, तदा वयम् अपि एतत् प्रश्नं कदापि न पृच्छामः यत् चक्रवृद्धि कुसीदस्य नियमः कुतः उद्भूतः। मम चिन्तनमस्ति यत् गणितशास्त्रं वस्तुतः चिन्तनस्य, समस्या समाधानस्य च एका कला अस्ति। एतदर्थम् अहं चिन्तयामि वयम् एवं किमर्थं कुर्वन्तः स्मः, एतत् अनेन प्रकारेण एव किमर्थं भवति इत्यादि प्रश्नान् यदि वयं सर्वे गणितशास्त्रे योजयेम तर्हि गणितशास्त्रं प्रति जनानां रुचिः अभिवर्धेत।
यतो हि यावता वयं कमपि विषयं न अवगच्छामः तावता अस्माकं मनः भयाक्रान्तम् एव भवति। एतदतिरिच्य अपि कथयामि, भासते यत् सर्वे चिन्तयन्ति गणितविषयः केवलं तर्काधृतः विषयः अस्ति, परम् एतदतिरिच्य गणितशास्त्रे सृजनशीलतायाः प्रामुख्यमपि भवति। यतः सृजनशीलतया एव वयं निर्धारितमार्गान् अतिक्राम्य स्वच्छन्दचिन्तनं कर्तुं प्रभवामः। एतादृशं च चिन्तनं ओलिम्पियाड् परीक्षाभ्यः अत्यन्तम् उपयोगी सिद्ध्यति। एतदर्थं मैथ्स ओलिम्पियाड् इत्यस्य अपि बहु महत्त्वम् अस्ति गणितशास्त्रं प्रति रुचिसंवर्धनाय। प्रधानमन्त्रीवर्य अपि आनन्दो इत्यसौ वक्तुकामः। आनन्दो भादुरी। नमस्ते प्रधानमन्त्रीवर्य, अहम् आनन्दो भादुरी गुवाहाटीतः। अहमिदानीमेव 12वीं कक्षाम् उत्तीर्णवान् अस्मि। अत्रत्यासु स्थानीयासु ओलिम्पियाड् परीक्षासु अहं 6-7 कक्षयोः अध्ययनावसरे सहभागं करोमि स्म। ततः आरब्धा एषा मम द्वितीया IMO सहभागिता आसीत्। द्वे अपि IMO परीक्षे मह्यम् अरोचताम्। अहं रुशीलस्य कथनेन च सहमतिं प्रकटयामि। अथैतत् अपि वक्तुम् इच्छामि, ये खलु गणितविषयात् बिभ्यन्ति ते धैर्यम् आश्रयेयुः। यतः गणितशास्त्रं येन क्रमेण पाठ्यते तेन क्रमेण तु नियमरटनपूर्वकं तया पद्धत्या एव शतप्रश्नानां समाधानं कार्यते। परं नियमः बुद्धः न वा इत्यत्र अवधानं न भवति। केवलं प्रश्नसमाधानं कुर्वन्तः भवन्तु इत्येव कथ्यते। नियमं रटित्वा अपि यदि परीक्षाकाले तं विस्मराम तर्हि किं भवेत्? अतः अहं निवेदयामि यत् नियमम् अवगच्छन्तु, यथा च ऋषिलः उक्तवान् धैर्यपूर्वकं तत्पश्यन्तु। यदि नियमः सम्यक्तया अधिगतः तर्हि शतप्रश्नानां व्यथालेखनं न करणीयं भवेत्। एकस्य द्वयोः वा प्रश्नानाम् अभ्यासेन समाधानानि भविष्यन्ति। गणितविषयात् भीतिः कदापि न करणीया। प्रधानमन्त्रीवर्य आदित्य सिद्धार्थ च भवन्तौ यदा प्रारम्भे वदन्तौ आस्तां तदा वार्ता सम्यक्तया न अभवत्। अधुना एतानि सर्वाणि मित्राणि श्रुत्वा भवन्तौ अपि अवश्यं किमपि वक्तुकामौ स्तः। अहं पुनरपि भवन्तौ पृच्छामि, आदित्यं सिद्धार्थं च किं भवन्तौ स्वीयानुभवान् उत्तमतया वक्तुम् इच्छतः, यान् श्रुत्वा देशवासिनः आनन्दिताः स्युः। सिद्धार्थः विविध देशानां स्पर्धी छात्रैः सह संवादः तत्र जातः। विविध संस्कृतीनाम् उपस्थापनं तत्र जातम्। छात्रैः सह वार्तालापः उत्तमतया अभवत्। तत्र च प्रसिद्धाः गणितज्ञाः मिलिताः। प्रधानमन्त्रीवर्य हरिः ओम्। आदित्यः बहु समीचीनः अनुभवः आसीत्। ते अस्मान् बाथ इति नगरं दर्शितवन्तः। सुन्दराणि रमणीयानि दृश्यानि तत्र आसन्। उद्यानानि प्रति ते नीतवन्तः। अथ च ते ऑक्सफोर्ड विश्वविद्यालयमपि अस्मान् दर्शितवन्तः। अतः तत्रत्य अनुभवः तु अत्युत्तमः अवर्तत। प्रधानमन्त्रीवर्यः भवतु सखायः, भवद्भिः सह सम्भाष्य मम प्रसन्नता वर्धिता अस्ति। अहं भवद्भ्यः सर्वेभ्यः अपि भूरिशः शुभकामनाः प्रकटयामि। यतो हि अहं जानामि एतत् प्रकारिकायै क्रीडापरायै परीक्षायै प्रभूतं लक्ष्याधृतं कार्यं करणीयं भवति। मस्तिष्कं तत्रैव निवेशनीयं भवति। कदाचित् परिवारजनाः अपि बहु भाषन्ते। प्रायः कथयन्ति, किमिदं गुणन विभजनाकलनादिकम् अहर्निशं करोति। भवतु नाम, मम पक्षतया भवद्भ्यः अनेकशः शुभकामनाः। भवन्तः देशस्य मानं वर्धितवन्तः, नाम च प्रकाशितवन्तः। धन्यवादाः मित्राणि, छात्राः धन्यवादाः। प्रधानमन्त्रीवर्यः धन्यवादाः। छात्राः धन्यवादाः महोदय। जय हिंद। प्रधानमन्त्रीवर्यः जय हिंद इति। भवद्भिः सर्वैः विद्यार्थिभिः सह सम्भाष्य आनन्दम् अनुभूतवान्। मन की बात प्रकल्पे भवन्तः विद्यार्थिनः संयुक्ताः अभवन्। अतः भवतां सर्वेषां कृते भूरिशः धन्यवादाः। मम विश्वासः अस्ति यत् गणितविषयस्य विद्यार्थिनाम् एतेषां युवमहारथिनां कथनं श्रुत्वा अन्ये युवानः अपि गणितविषयम् आनन्देन अध्येतुं प्रेरिताः भविष्यन्ति। मम प्रियाः देशवासिनः, मन की बात प्रसंगे अधुना अहं तद्विषयं सम्भाजयितुम् इच्छामि येन प्रत्येकं भारतीयस्य ललाटं गौरवेण उन्नतं भविष्यति।
परं ततः पूर्वमहं प्रश्नमेकं प्रष्टुमिच्छामि। अपि भवद्भिः चदायदेव मैदाम इत्यस्य नाम श्रुतमस्ति? यदि भवद्भिः न श्रुतं तर्हि इदानीं पौनः पुन्येन श्रोष्यन्ति, अन्यान् च महतोत्साहेन कथयिष्यन्ति। असमस्य चदायदेव मैदाम स्थलं यूनेस्को संस्थया विश्वदाय स्थलेषु समावेशितम्। अस्यां सूचौ एतत् भारतस्य 43तमं पूर्वोत्तरस्य च प्रथमं स्थलं भविष्यति। सखायः, भवतः मनसि प्रश्नोऽयम् अवश्यमेव उद्भवेत् यद् एतत् चराईदेव मैदाम इति वस्तुतः किमस्ति, एतच्च एतावत् विशेषं कथमस्ति। चराईदेव इत्यस्य अर्थः अस्ति पर्वते प्रकाशमानं नगरमिति। एतत् अहोम राजवंशस्य प्रथमा राजधानी अवर्तत। अहोम वंशस्य जनाः स्वीय पूर्वजानां शरीराणि तेषां च मूल्यवन्ति वस्तूनि परम्परारूपेण विशिष्टे भूक्षेत्रे स्थापयन्ति स्म। मैदाम इति पर्वतसदृशा संरचना भवति, यस्योपरि मृत्तिका आच्छादिता जायते। अधश्च एकः अधिका वा प्रकोष्ठा भवन्ति। एतत् क्षेत्रम् अहोम साम्राज्यस्य दिवंगतानां राज्ञां गणमान्य जनानां च कृते श्रद्धायाः प्रतीकभूतमस्ति। स्वीय पूर्वजानां कृते सम्मान प्रदर्शनस्य एषः अतीव अद्वितीयः उपायः अस्ति। अस्मिन् स्थाने सामुदायिक पूजा अपि भवति स्म। सखायः, अहोम साम्राज्यस्य विषये अन्याः सूचनाः भवन्तम् इतोप्यधिकं विस्मितं करिष्यन्ति। एतत् साम्राज्यं 13 शताब्दतः 19तमस्य शताब्दस्य आरम्भपर्यन्तं प्रावर्तत। एतावत् कालपर्यन्तं कस्यचिदेकस्य साम्राज्यस्य सातत्यं बहु विशिष्टमस्ति। संभवतः अहोम साम्राज्यस्य सिद्धान्ताः विश्वासाः च एतावन्तः प्रबलाः अवर्तन्त यत् तैः एतद् राजवंशम् एतावत् कालपर्यन्तं सन्धारितम्। अहं स्मरामि यदस्मिन्नेव वर्षे मार्च मासे 9 तिथौ मया अदम्य साहसस्य शौर्यस्य च प्रतीकभूतस्य महतः अहोम योद्धुः लसित बोरफुकनस्य उच्चतमायाः प्रतिमायाः अनावरणस्य सौभाग्यम् अधिगतमासीत्। कार्यक्रमेऽस्मिन् अहोम समुदायस्य आध्यात्मिक परम्पराणाम् अनुसरणं मम कृते विशिष्टः भिन्नः चानुभवः आसीत्। लसित मैदाम क्षेत्रे अहोम समुदायस्य पूर्वजेभ्यः सम्मान प्रदर्शनस्य सौभाग्यं मम कृते महती उपलब्धिः अवर्तत। साम्प्रतं चराईदेव मैदाम इत्यस्य विश्वदाय स्थलरूपेण प्रतिष्ठापनेन अत्र अधिकाः पर्यटकाः आगमिष्यन्ति। भवन्तः अपि स्वीयासु भावी पर्यटन योजनासु एतत् स्थलम् अवश्यं समावेशयन्तु। सखायः, कोऽपि देशः आत्मनः संस्कृतौ गौरवं धारयन्नेव अग्रे सर्तुमर्हति। भारतेऽपि एतादृशाः बहवः प्रयासाः विधीयमानाः सन्ति। एतादृशः एव एकः प्रयासः प्रोजेक्ट परि इत्यस्ति। इदानीं भवन्तः परिशब्दं श्रुत्वा भ्रमिता न भवन्तु, यतोहि एषा परि स्वर्गीया कल्पना नास्ति, अपितु पृथिवीमेव स्वर्गं करोति। परि इत्यस्य व्याख्या भारतस्य लोककलाः इत्यस्ति। परि आख्य प्रकल्पः लोककलाः जनप्रियाः कर्तुम् उदीयमानान् कलाकारान् एकस्मिन्नेव मञ्चे संयोजयितुं प्रमुखः माध्यमः अस्ति। भवद्भिः अवश्यं दृष्टं भवेत् यत् मार्गपार्श्वेषु भित्तिषु भूम्यन्तर्मार्गेषु च अतीव सुन्दराणि दृश्यानि चित्रितानि सन्ति। एतानि चित्राणि कलाकृतयश्च तैरेव कलाकारैः निर्मिताः, ये परिआख्येन प्रकल्पेन सम्बद्धाः सन्ति। एतेन अस्माकं सार्वजनिक स्थानानां सौन्दर्यं वर्धते, सहैव च अस्मदीयां संस्कृतिं जनेषु प्रियतरां कर्तुमपि साहाय्यम् अवाप्यते। उदाहरणार्थं देहल्याः भारत मण्डपं पश्यन्तु, यत्र अखिलदेशस्य उत्कृष्टानां कलारूपाणां दर्शनं भवति। देहल्याम् अनेकेषु अन्तर्मार्गेषु उपरिगामि सेतुषु च भवन्तः एतादृशानां लोककलानां दर्शनं कर्तुमर्हन्ति। अहम् अध्यर्थयामि यत् कला संस्कृति अनुरागिणः अपि एतासु लोककलासु अधिकतरं कार्यं कुर्वन्तु। एतेन अस्माकम् आधारेषु गर्वभावस्य सुखानुभूतिः भविष्यति। मम प्रियाः देशवासिनः, मन की बात प्रसारणे अधुना वर्णानां चर्चां करिष्यामः।
एतादृशानां वर्णानां यैः हरियाणा राज्यस्य रोहतक जनपदस्य 250 महिलानां जीवनेषु समृद्धिवर्णं पूरितमस्ति। हस्तवेमोद्योगेन सम्बद्धाः एताः महिलाः पूर्वं लघुविपणिषु स्वल्पकार्यैः जीवनयापनं कुर्वन्ति स्म। परं जीवने अग्रेसरणस्य आकांक्षा सर्वेषु भवति इति कृत्वा एताभिः उन्नति स्वयं सहायता समूहेन साकं संयोजनस्य निर्णयः विहितः। अनेन समूहेन सम्मिल्य ताभिः खण्डमुद्रणे रञ्जने च प्रशिक्षणम् अधिगतम्। वस्त्रेषु वर्णमायां प्रसारयन्त्यः एताः महिलाः अद्य लक्षाधिकानि रूप्यकाणि अर्जयन्ति। ताभिः निर्मितानां शय्यावर्णानां शाटिकानाम् उत्तरीयाणां च विपणिषु महती अभियाचना वर्तते। सखायः रोहतक जनपदस्य एतासां महिलानाम् इव देशस्य विभिन्न भागेषु शिल्पिनः हस्तवेम कार्यं लोकप्रियं कर्तुं सप्रयासाः सन्ति। ओडिशायाः सम्बलपुर शाटिकाः भवेयुः, मध्यप्रदेशस्य माहेश्वरी शाटिकाः वा, महाराष्ट्रस्य पैठाणी भवेत्, विदर्भस्य हस्तखण्ड चित्रांकनं वा, एवमेव हिमाचलस्य भूटिकोराङ्कवः और्णिकानि वस्त्राणि च भवन्तु अथवा जम्मूकाश्मीरस्य कनीराङ्कवः, देशस्य प्रत्येकं कोणे हस्तवेम शिल्पिनां कार्यं दृश्यमानमस्ति। भवन्तः त्वेतत् अवश्यं जानन्तः स्युः यत् कतिपयेष्वेव दिनेषु ऑगस्ट मासस्य 7 दिनाङ्के वयं राष्ट्रिय हस्तवेम दिवसम् आचरिष्यामः। अद्यत्वे यथा हस्तवेमोत्पादैः जनानां हृदयेषु स्थानं गृहीतमस्ति तद्वस्तुतः अतीव सफलं प्रबलं चास्ति। अधुना बहवः नैज समवायाः अपि AI इति कृत्रिम प्रज्ञया हस्तवेमोत्पादानां सन्धारणीयानां परिधानाचरणानां प्रचारं कुर्वन्ति। कोश AI, हैंडलूम इंडिया, डी जंक, नोवाटेक्स, ब्रह्मपुत्र फेबल्स सदृशाः बहवः स्टार्टअप संस्थाः अपि हस्तवेमोत्पादानां लोकप्रियकरणे संलग्नाः सन्ति। अहमेतत् दृष्ट्वा अतीव प्रसन्नः अभवम् यत् बहवः जनाः स्वीयान् स्थानीयान् उत्पादान् अपि लोकप्रियान् विधातुं प्रयतमानाः वर्तन्ते। भवन्तः अपि स्वीयान् स्थानीयोत्पादान् #myproductmypride इति नाम्ना सामाजिक संचार माध्यमेषु उपारोपयन्तु। भवताम् एषः लघुः प्रयासः अनेकेषां जनानां जीवनं परिवर्तयिष्यन्ति। मित्राणि, हस्तवेमेन सहैव अहं खादी विषयेपि वक्तुमिच्छामि। भवत्सु अनेके जनाः स्युः ये पूर्वं कदापि खाद्योत्पादानां प्रयोगं न कुर्वन्ति स्म, परमद्यत्वे सगर्वं खादीं धारयन्ति। अहमेतत् सूचयन्नपि आनन्दम् अनुभवामि यत् खादी ग्रामोद्योगस्य व्यवसायः प्रथमवारं 1.5 लक्षकोटि रूप्यकाणि अतिक्रान्तवान् अस्ति। कल्पयन्तु, 1.5 लक्षकोटि रूप्यकाणि। अपि च भवन्तः जानन्ति वा यत् खादी विक्रयः कियान् वर्धितः? प्रतिशतं 400मितः। खादी इत्यस्य हस्तवेमोत्पादानां च वर्धमानेन विक्रयेण महत्संख्यायां नूतनाः वृत्त्यवसराश्चापि उपकल्पिताः सन्ति। अनेन उद्योगेन सर्वाधिकाः महिलाः सम्बद्धाः सन्ति, येन सर्वाधिकः लाभः अपि ताभिरेव अर्ज्यते। मम पुनराग्रहः अस्ति यत् भवतः सकाशं भिन्न प्रकारकाणि वस्त्राणि भवितुम् अर्हन्ति, परं यदि भवता अद्यावधि खादी वस्त्राणि न क्रीतानि तर्हि अस्मिन्नेव वर्षे क्रीणन्तु। ऑगस्ट मासः आगतः, एषः स्वातन्त्र्य अर्जनस्य मासः, क्रान्तिमासश्चास्ति। खादी क्रयणार्थम् अस्मात् श्रेष्ठः अवसरः कः भविष्यति? मम प्रियाः देशवासिनः, मया भवद्भिः सह मन की बात इत्यस्मिन् बहुधा मादकद्रव्याणाम् आह्वानविषये चर्चा विहिता अस्ति। प्रत्येकं परिवारस्य चिन्ता भवति यत् तस्य बालः कुतश्चित् मादकद्रव्यैः उपहृतः न भवेदिति। यदि गृहे कोऽपि सदस्य एतेन व्यसनेन गृहीतः जायते तर्हि समग्र परिवारः व्याकुलः भवति। अधुना एतादृशानां जनानां साहाय्यार्थं सर्वकारेण मानस नाम्ना विशेष केन्द्रम् उद्घाटितमस्ति। मादकद्रव्य विरुद्धं प्रवर्तिते संघर्षे एतत् महत् सोपानमस्ति। कतिपयदिनेभ्यः पूर्वमेव मानस इत्यस्य साहाय्यकर दूरभाषसेवायाः जालद्वारस्य च समारम्भः विहितः। सर्वकारेण 1933
3 इति निःशुल्कं दूरभाष सम्पर्कः प्रसारितः। संख्याक्रमेऽस्मिन् दूरभाषेण सम्पर्कं कृत्वा कोऽपि पीडितः आवश्यकं निर्देशं पुनर्वास सम्बद्धां सूचनां वा प्राप्तुमर्हति। यदि कस्यचित् पार्श्वे मादक द्रव्य सम्बद्धा कापि अन्या सूचना अस्ति तदाप्यसौ दूरभाष सम्पर्कं कृत्वा मादक द्रव्य नियन्त्रण विभागेन सह सम्भाजयितुमर्हति। मानस इत्यनेन सह सम्भाजिता प्रत्येकं सूचना गोपनीया भवति। भारतं मादक द्रव्य मुक्तं कर्तुं संलग्नेभ्यः सर्वेभ्यः जनेभ्यः, परिवारेभ्यः, संस्थाभ्यश्च मम निवेदनमस्ति यत् भवन्तः मानस साहाय्यकर दूरभाष सेवायाः प्रभूतोपयोगं कुर्वन्तु। मम प्रियाः देशवासिनः, श्वः अखिल विश्वे व्याघ्र दिवसः आचरिष्यति। भारते तु व्याघ्रः अस्माकं संस्कृते अभिन्नांशः अवर्तत। वयं सर्वे अत्र व्याघ्र सम्बद्धाः कथाः शृण्वन्तः एव विकसिताः स्म। वनं परिवर्तिषु ग्रामेषु सर्वे जानन्ति यत् व्याघ्रेण सह सद्भावेन कथं जीवितव्यम्। अस्माकं देशे तादृशा बहवः ग्रामाः सन्ति यत्र मनुष्याणां व्याघ्राणां च मध्ये कदापि विग्रहः न भवति। परं यत्र एतादृशी स्थितिः भवति तत्रापि व्याघ्राणां रक्षणार्थम् अपूर्वोपायाः विधीयन्ते। जनसहयोगस्य एतादृशः एव एकः प्रयासः कुल्हाड़ी बंद पंचायत इत्यस्ति। एतदभियानं राजस्थानस्य रणथम्भौर क्षेत्रे आरब्धम्। स्थानीय समुदायैः शपथः गृहीतः यत् ते परशुना साकं वने न गमिष्यन्ति, वृक्षान् च नैव कर्तयिष्यन्ति। एतेनेकेन निर्णयेन अत्रत्यानि वनानि पुनः हरितानि जायन्ते। व्याघ्राणां च कृते श्रेष्ठः परिवेशः सन्नद्धः भवति। सखायः महाराष्ट्रस्य ताडोबा अंधारी व्याघ्र संरक्षण क्षेत्रं व्याघ्राणां प्रमुखेषु निवासस्थानेषु अन्यतममस्ति। अत्रत्यैः स्थानीयैः समुदायैः विशेषतः अस्माकं गौंड माना जनजातीयैः भगिनी भ्रातृभिः जैव पर्यटनस्य दिशायां द्रुतगत्या पदसन्धारणं विहितमस्ति। तैः वनेषु स्त्रियाश्रयः न्यूनीकृतः येन अत्र व्याघ्राणां सञ्चरणादिकं गतिमत्तरं जायेत। आन्ध्रप्रदेशस्य नल्लामलाई पर्वतेषु निवसतां चेंचू जनजातेः प्रयासाः अपि भवतः विस्मितान् करिष्यन्ति। तैः व्याघ्र निरीक्षकत्वेन अरण्येषु वन्यजन्तूनां सञ्चरणादिकस्य प्रत्येकं सूचना संगृह्यते। अनेन सहैव तैः क्षेत्रेषु अवैधकार्याणाम् अन्वीक्षणमपि विधीयते। तथैव उत्तरप्रदेशस्य पीलीभीत क्षेत्रे प्रवर्तमानस्य व्याघ्रमित्र कार्यक्रमस्यापि बहु चर्चा भवति। अस्य अन्तर्गतं स्थानीयजनेभ्यः व्याघ्रमित्ररूपेण कार्यनिभालनस्य प्रशिक्षणं दीयते। एतानि व्याघ्रमित्राणि सावधानतया प्रयासं कुर्वन्ति यद् व्याघ्राणां मनुष्याणां च मध्ये कोऽपि विग्रहः न भवेत्। देशस्य विविध भागेषु एतादृशाः बहवः प्रयासाः प्रचलन्ति। मयात्र कतिपयानामेव प्रयासानां चर्चा विहिता अस्ति, परमहम् अतीव सन्तुष्टः अस्मि यदेषः जनसहयोगः व्याघ्राणां संरक्षणार्थं बहु उपयोगी अस्ति। एतादृशैः एव प्रयासैः भारते व्याघ्राणां संख्या प्रतिवर्षम् एधमाना अस्ति। एतत् ज्ञात्वा भवन्तः प्रसन्नाः गर्विताश्च भविष्यन्ति यद् विश्वे व्याघ्राणां संख्यायाः प्रतिशतं 70% अस्माकं देशे एवास्ति। चिन्तयन्तु, प्रतिशतं 70% व्याघ्राः। एतेनेव अस्माकं देशस्य विभिन्नेषु भागेषु अनेकानि व्याघ्र संरक्षण वनानि स्थापितानि सन्ति। सखायः व्याघ्राणां संख्यायां वृद्ध्या सहैव अस्माकं देशे वनक्षेत्रमपि तीव्रतया वर्धमानमस्ति। अस्मिन्नपि सामुदायिक प्रयासैः महती सफलता प्राप्यते। विगते मन की बात प्रसारणे मया भवद्भिः साकं एक पेड़ मां के नाम इति कार्यक्रमस्य चर्चा कृता आसीत्। अहं प्रसन्नोऽस्मि यत् देशस्य विभिन्नेषु भागेषु बहुसंख्याकाः जनाः अभियानेऽस्मिन् सम्मिलिताः भवन्ति। केवलं कतिपयदिनपूर्वं स्वच्छतायाः कृते प्रसिद्धे इंदौर नगरे एकः विशिष्ट कार्यक्रमः आयोजितः। अत्र एक पेड़ मां के नाम इति कार्यक्रमे एकस्मिन्नेव दिने 2 लक्षाधिकाः पादपाः आरोपिताः। भवन्तः अपि स्वमातुः नाम्ना पादपारोपणस्य अभियानेऽस्मिन् सम्मिलिताः भूत्वा आत्मचित्रं गृहीत्वा सामाजिक संचार माध्यमेषु उपारोपयन्तु। अस्मिन् अभियाने सम्मिलितः भूत्वा भवन्तः स्वमातुः, पृथ्वीमातुः च कृते
किमपि विशेषस्य सम्पादनस्य आभासं करिष्यन्ति। मम प्रियाः देशवासिनः, ऑगस्ट मासस्य 15 दिनाङ्कः अधुना दूरं नास्ति। साम्प्रतं तु ऑगस्ट मासस्य 15 दिनाङ्केन साकं हर घर तिरंगा इति अन्यम् अभियानमपि समायोजितमस्ति। विगतेभ्यः कतिपय वर्षेभ्यः तु सम्पूर्ण देशे प्रतिगृहं त्रिरंगा इति अभियानस्य कृते सर्वेषु प्रभूतोत्साहः सञ्जायते। दरिद्रः भवतु धनिकः वा, लघुगृहं भवेत् बृहद्गृहं वा, सर्वे त्रिवर्णम् उत्तोल्य गर्वम् अनुभवन्ति। त्रिवर्णेन सह आत्मचित्रं गृहीत्वा सामाजिक संचार माध्यमेषु प्रकाशनस्य अपि उन्मादः दृश्यते। भवद्भिः अवश्यम् अनुभूतं भवेत्, यदा परिवेशे समाजे वा प्रत्येकं गृहे त्रिरङ्गः तरङ्गायते तदा क्षणेनैव अन्येषु अपि गृहेषु त्रिरङ्गः स्थापितः दृश्यते। अस्यार्थः अस्ति यत् प्रतिगृहं तिरंगा इति अभियानं त्रिरङ्गध्वजस्य सम्माने अद्वितीयोत्सवः सञ्जातः। अधुना तस्मिन् विषये विविधाः नवाचाराः अपि सञ्जायमानाः सन्ति। यथा यथा ऑगस्ट मासस्य 15 दिवसाः समीपमागच्छति तथा तथा गृहेषु, कार्यालयेषु, कारयानेषु च त्रिरङ्गस्य प्रदर्शनार्थं विविधाः उत्पादाः दृश्यमानाः जायन्ते। केचन जनाः तु स्वमित्रेभ्यः, प्रतिवेशिभ्यः च त्रिरङ्गध्वजानां वितरणमपि कुर्वन्ति। त्रिवर्णविषये एषः उत्साहः आनन्दश्चास्मान् परस्परं संयोजयति। सखायः, यथा पूर्वं वर्षेऽस्मिन् भवन्तः हरघरतिरंगा.com इत्यत्र त्रिवर्णेन साकं स्वीयम् आत्मचित्रम् अवश्यमेव उपारोपयिष्यन्ति, तथा चाहं भवद्भ्यः अन्यमपि स्मरणं कारयितुमिच्छामि यत् प्रतिवर्षम् ऑगस्ट मासस्य 15 दिनाङ्कात् पूर्वं भवन्तः मह्यं बहून् उपक्षेपान् प्रेषयन्ति। वर्षेऽस्मिन् भवन्तः स्वीयोपक्षेपान् मम कृते अवश्यं प्रेषयन्तु। भवन्तः माइगोव अथवा नमो ऐप माध्यमेन स्वीयान् परामर्शान्, उपक्षेपान् च प्रेषयन्तु। अहम् अधिकाधिकान् उपक्षेपान् ऑगस्ट 15 दिवसस्य स्वीये संबोधने समावेशयितुं प्रयासं विधास्यामि। मम प्रियाः देशवासिनः, मन की बात प्रकरणे भवद्भिः सह मिलित्वा बहु आनन्दः जातः। आगामिनि काले देशस्य नूतनाभिः उपलब्धिभिः, जनसहभागितायाश्च अभिनवैः प्रयासैः साकं पुनः मेलिष्यामः। भवन्तः मन की बात प्रसारणस्य कृते स्वीयान् परामर्शान् अवश्यं प्रेषयन्तु। अनागतकाले बहवः पर्वोत्सवाः अपि आगच्छन्ति। सर्वेषाम् उत्सवानां कृते भवद्भ्यः प्रभूताः शुभकामनाः। भवन्तः सपरिवारम् उत्सवानाम् आनन्दम् अनुभवन्तु। देशस्य कृते किमपि नूतनं सम्पादयितुम् ऊर्जां च सततं धारयन्तु। नैकाः धन्यवादाः। नमस्कारः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।